हरिः ॐ गुरुते तस्मात् गुरुते तस्मादाहुराहुस्तस्मात् गुरुते तस्मादाहुराहुस्तस्मादाहुर्यो य आहुस्तस्मादाहुर्यः आहुर्यो य आहुराहुरस्य आहुराहुर्यस्य यस्य जयो यस्यैवमेवं जयो यस्यैवम् शैवमेवं च शैवं वेद वेदैवं च शैवं वेद एवं वेद वेदैवमेवं वेद यो यो वेदैवमेवं वेदयः वेद यो यो वेद वेद यच्च यो वेद वेद यच्च यच्च जयो यच्च नन जयो यच्च न च नन च जन कदा कदा वच जन कदा न कदा कदा नन कदा पुत्रस्य कदा नन कदा पुत्रस्य कदा पुत्रस्य कदा कदा पुत्रस्य केवलं पुत्रस्य कदा कदा पुत्रस्य केवलं पुत्रस्य केवलं पुत्रस्य केवलं कदा कदा केवलं पुत्रस्य केवलं कदा कदा केवलं कदा साधारणं कदा केवलं कदा साधारणं कदा कदा साधारणं विदुः पितुः साधारणं कदा कदा साधारणं विदुः साधारणं विदुः पितुः साधारणं विदुरिति पितुः साधारणं विदुरिति पितुरिति पितुः पितुरित्यस्कन्नमस्कन्नमिति पितुः पितुरित्यस्कन्न इत्यस्कन्नं स्कन्नमतिच्योतिस्कन्नः मेवैवास्कन्नमितीत्यस्कन्नमेव अस्कन्नमेवैवास्कन्नमस्कन्नमेव तत्तदेवास्कन्नमस्कन्नमेव तत् एव तत्तदेवैव तद्यद्यत्तदेवैर्यद् तद्यच्च तत्तद्यत्प्रयोजेषु प्रयाजेषु यत्तत्तत्प्रयाजेषु यत्प्रयाजेषु प्रयाजेषु यद्यत्प्रयोजेष्टिस्वेष्टिस्वेषु प्रयाजेषु यद्प्रयाजेषु स्तेषु प्रयाजेष्टिस्तेष्टिस्वेषु प्रयाजेषु प्रयाजेष्टिस्वेषु स्कन्दते स्कन्दतिष्ठेषु प्रयाजेष्टिस्वेषु स्कन्दते प्रयाजेष्टिति प्रयाजेषु इष्टेषु स्कन्दति स्कन्दतिष्ठेष्टिस्वेषु स्कन्दते गायत्रे स्कन्दतिष्वेष्टिस्वेषु स्कन्दते गायत्रे स्कन्दते स्कन्दते गायत्रे वैव गायत्रे स्कन्दते गायत्रे वा गायत्रे देव गायत्रेव तेन तेनैव गायत्रेव तेन एव तेनैव तेन गर्भं तेन वैव तेन गर्भं तेन गर्भं दत्ते गर्भं तेन गर्भं दत्ते गर्भं दत्ते गर्भं दत्ते सा दत्ते गर्भं दत्ते सा दत्ते सा प्रजां सा दत्ते सा प्रजां सा प्रजां सा प्रजां पशून् प्रजां सा प्रजां पशून् प्रजां पशुः यजमानाय पशून् प्रजां पशून् यजमानाय प्रजामिते प्रजां पशूं यजमानाय पशून् यजमानाय प्रयजमानाय पशून् यजमानाय यजमानाय प्रजनयते प्रयजमानाय प्रजनयति ॐ शान्ति शान्ति शान्तिः।